सुप्रभातं छात्राः, स्वागतं, शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। अद्य वयं नवम्यां कक्षायां कारक उपपद विभक्तयः इति पाठं पठन्तः स्मः। My dear students, welcome to online classes. Today in class 9th we are studying the कारक उपपद विभक्तयः. Yesterday we have completed Prathama Vibhakti and Dvitiya Vibhakti. Today we will continue from Dvitiya and start the Tritiya Vibhakti. Tritiya Karakam Prathamam Kartrukarakam, Dvitiya Karma Karakam, Tritiya Karna Karakam Bhavati. Rama Patrani Pashyanti. अभ्यासः अपि अस्माभिः साधितः आसीत्. अस्तु, उदाहरण अनुसारं लिखता. द्वितीया विभक्ति यथा जनं, जनौ, जनान्. मनुष्य शब्दस्य द्वितीया विभक्ति मनुष्यं, मनुष्यौ, मनुष्यान्. रामं, रामौ, रामान् इतिवत्. पुरुष, पुरुषं, पुरुषौ, पुरुषान्. शाखा आकारान्त स्त्रीलिङ्गे अस्ति. शाखां, शाखे, शाखाः. लता, लतां, लते, लताः. जिह्वां, जिह्वां, जिह्वे, जिह्वाः. नपुंसकलिङ्गे पत्र शब्दः. पत्रं, पत्रे, पत्राणि. फल शब्दः फलं, फले, फलानि. पुष्प शब्दः पुष्पं, पुष्पे, पुष्पाणि इति भवति. कर्मकारकं द्वितीया विभक्तिं च प्रयुज्य प्रदत्तम् उदाहरणम् अनुसृत्य पञ्चवाक्यानि लिखता. कौमुदी संस्कृतं पठति. वत्सला आम्रं खादति. भरतः क्षीरं पिबति. शिवं कदलीफलं खादति. हर्षित किशोरः पाठं पठति. एवं पीयूषः अमृतं पिबति. शिवं ग्रामं गच्छति. सुप्रीतः क्रीडां क्रीडति. वेङ्कटेशः देवं नमति. इतिवत् अस्माभिः अत्र वाक्यानि रचयितुं शक्यन्ते. कोऽपि अस्ति वा पञ्चवाक्यानि रचयितुं समर्थः? Can anybody tell 5 sentences? कः वदति? Sir, I can try. हाँ, वदतु. Sir, शिवं राजा पाठं लिखति. अहं फलं खादति. खादामि. खादामि. And sir, वयं पाठं पठामः. Bharat, Sanket is waiting there. Please get him. Answer. संकेत संस्कृत कक्षायां प्रविशति. आगच्छति. संस्कृत कक्षाम् आगच्छति. समीचीनम्. अग्रे 3 वाक्यानि अभवन् खलु? इतोपि 2 वाक्ये. सर, शिवम् आम्रफलं खादति. उत्तमम्. अध्यापकः पाठं पठिष्यति. पाठयति, पठिष्यति. उत्तमं, समीचीनम्. अग्रे चलामः. कारणं, करणं तृतीया विभक्तौ करणकारकम् अस्ति. अत्र पश्यन्तु. अधोलिखितानि उदाहरणानि पठत. मेघैः वर्षा भवति. सरोवरः कमलैः भाति. वृक्षः पुष्पैः शोभते. उपवनं वृक्षैः शोभते.
वृक्षः शाखाभिः शोभते, वानरः कर्णाभ्यां बधिरः। उपरि यानि पदानि सन्ति पुष्पैः, वृक्षैः, शाखाभिः, कर्णाभ्याम्, उपरि यानि रेखाङ्कितानि सन्ति तानि करणकारके सन्ति। करणं नाम साधनम्, इन्स्ट्रुमेण्ट्, वाट् इस् हेल्पिङ्ग् एड्। करणकारके तृतीया विभक्तिः भवति। वेन् करणं मीन्स् हेल्पिङ्ग् इन्स्ट्रुमेण्ट्, देर् वी यूस् आल्वेस् तृतीया विभक्तिः। करणकारकस्य हिंदी भाषायां चिह्नं भवति से के द्वारा, उसके द्वारा, उससे, by or with in English we call it. I eat with spoon, is it? The police has hit him with stick. एवं अत्र पश्यन्तु उदाहरणानि। बंदर आंख पर हाथ रखे, सह नेत्राभ्याम। सह कः अस्ति? हाँ, बंदर के साथ मदारी, वानरेण सह कः अस्ति? मदारी रस्सी दूर करता है, रज्वा किं प्रयोजनम्? ओहो, एतत् किम्, अहमपि न जानामि। उपरि लिखितानि यानि रेखाङ्कितानि पदानि सन्ति तानि उपपदविभक्तेः सन्ति। अंगविकारे तृतीया विभक्तिः प्रयुज्यते। Whatever you don't have there, tritiya vibhakti, as I have told you, saha, samam, sakam, sardham, these four words means the same. All these words means with. That means aham mitrena saha, mitrena samam, mitrena sakam, mitrena sardham chalami iti. एतेषां शब्दानाम् अर्थः भवति सात्, with. एतेषां योगेऽपि तृतीया विभक्तिः प्रयुज्यते. This you have to keep in mind very much because it will be coming in the examination. शिवम राज वदतु भो, एतत् पठतु। नास्ति वा शिवम राज? कः पठितुं शक्नोति? पठतु पठतु। गृहे आनन्दमय वातावरणं बालैः भवति। उत्तमम्। विद्यालयत्वं छात्रैः भवति। What is meaning? Sir, school is running with students. School becomes school by the students. Yes, sir. Okay, now we are not having school because students are not there. Really missing you all. Sir, what is this, sir? First word, sir? रङ्गशालायाः शोभाः उत्सवे भवति। उत्तमम्। सभागारे जनाः विदुषां सह चर्चा कुर्वन्ति। अशुद्धम्। विद्वद्भिः। Yes, sir. विद्वद्भिः इति तृतीया विभक्ति। विदुषाम् इति what meaning, sir? By scholars. In the auditorium people discuss with the scholars. Yes, sir. अधोलिखित श्लोकेभ्यः तृतीया विभक्ति युक्त पदानि चित्वा लिखत। सत्येन धार्यते पृथ्वी, सत्येन तपते रविः, सत्येन वाति वायुश्च, सर्वं सत्ये प्रतिष्ठितम्। तृतीया विभक्त्यन्तं पदं किमस्ति? सत्येन इति। इदानीं शिवम् इदानीं वदतु। मनसा चिन्तितं कार्यं वाचा नैव प्रकाशयेत्, मंत्रेण रक्षयेत् गूढं, कार्ये चापि नियोजयेत्। This is what your seniors tell you. What is मनसा? तृतीया विभक्तिः अस्ति। Again, वाचा इति तृतीया विभक्तिः अस्ति। अनन्तरं मंत्रेण इति तृतीया विभक्तिः अस्ति।
मनसा चिंतितं कार्यं whatever you think in mind वाचा नैव प्रकाशयेत् don't reveal it with your words मंत्रेण रक्षयेत् गूढ़ं just like the secrets should be kept like mantras कार्ये चापि नियोजयेत् it should be kept in the work not in the words clear if something you are thinking good keep it now कः पठति हाँ सुप्रीत पठतु भो पु- पुत्- पुत्राश्च विविधौ विविधैः विविधैः शीलोन्नैः शीलैर्नियोज्याः शीलैर्नियोज्याः सततं वृद्धैः नीति नीतिज्ञा नीतिज्ञाः शीलसम्पान भवन्ति कुलपूजिता कानि पदानि सन्ति तृतीया विभक्तौ शील शीलैः गुड शीलैः बिफोर दैट बिफोर दैट विविधैः sir. विविधैः विविधैः शीलैः बुद्धैः बुधैः these three words are बुधैः बुधः नाम पंडितः समीचीनम् अग्रे चलामः कः पठति संकेत पठतु भो दरिद्रता धीरतया विराजते वस्त्रता शुभ्रतया विराजते कदन्नता चोष्णतया विराजते ब्यूटिफुल कुरूपता शीलतया विराजते ब्यूटिफुल ब्यूटिफुल व्हाट ए ब्यूटिफुल श्लोक न अत्र तृतीय विभक्ति ಅಂತ ಪದಾನಿ ಕಾನಿ दरिद्रता sir. दरिद्रता एकवचन प्रथमा विभक्ति लता लते लताः लतां लते लताः लतया धीरतया शुभ्रतया चोष्णतया शीलतया what a beautiful meaningful shloka it is if you are poor even though you can shine if you are brave daridrata means poor धीरतया विराजते if you are brave you will get reputed virajate you will shine kuvastrata you don't have proper cloth but still if you have the cleanliness you will shine is it not Yes. even though you are poor if your clothes are clean people will respect you kadannata means not good food if it is given served hot then what will happen it will be very tasty is it afternoon whatever is left out in the night they will make it as a chitrana and they will serve then it will be very tasty is it kurupata somebody is not looking good his looks are not good but if his character is good he will shine understood say yes or no my dear boy Yes, sir. इदानीम् उदाहरणानुसारं तृतीया विभक्तिं लिखत निर्धन तृतीया निर्धनेन निर्धनाभ्यां निर्धनैः जन कः वदति हर्षित किशोर वदतु भो जन जनेन जनाभ्यां जनैः धनिक धनिकेन धनिकाभ्यां धनिकैः स्त्रीलिंगे शाखा शाखया शाखाभ्यां शाखाभिः लता लतया लताभ्यां लताभिः रमा
रमया रमाया रमाभ्याम रमाभिः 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 कोष्टकात् उचितं पदं चित्वा रिक्तस्थानानि पूरयत कः पूरयति भरत पूरयतु भो पुत्र जनकेन सह गच्छति उत्तमं सः जनः हम्म, डैश अन्धः तथापि हम्म। पराश्रितः नास्ति हम्म। किम् कथम् अन्धः नेत्राभ्याम् अन्धः समीचीनं हा। डैश हीनः पशुभिः समानः विद्या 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 सर विद्यया विद्यया हीनः पशुभिः समान विद्या विद्ये विद्याः विद्यां विद्ये विद्याः विद्यया नेक्स्ट डैश किं प्रयोजनं धनेन धनेन किं प्रयोजनं हा। सः डैश बधिरः अस्ति सः कर्णेन बधिरः अस्ति एवं वा if one ear is not audible then do you call him deaf नो both ears should be not audible then only you will call him dumb deaf कर्णाभ्यां बधिरः अस्ति अस्तु अत्र पश्यन्तु तालिकां दृष्ट्वा वयं जानीमः ज अधिकं नैः जनैः जलैः जपैः तृतीय विभक्ति बहुवचनं भवति गुहाभिः स्त्रीलिङ्गे लताया लताभ्यां लताभिः इतिवत् गुहाभिः गुरुभिः गुटिकाभिः इति बहुवचनं भवति करणकारकं तृतीया विभक्तिं प्रयुज्य प्रदत्तम् उत्तरम् अनुसृत्य पञ्चवाक्यानि लिखत ओहो अतीव सुलभम् अस्ति यथा गौतमी कलमेन लिखति काशिका यानेन गच्छति पीयूषः विमानेन गच्छति संकेतः कार्यानेन गच्छति भरतः नौकया गच्छति हर्षित किशोरः रेल यानेन गच्छति शिवम कुमारः द्विचक्रिका वाहनेन गच्छति द्विचक्रिकया गच्छति सुप्रीतः चमसेन खादति वेंकटेशः हस्ताभ्यां नमति got it can anybody tell वदतु सः कन्दुकेन सह क्रीडति कन्दुकेन क्रीडति सः शिवमः फलेन खादति किं किं सः शिवमः फलेन खादति फलेन कथं खादति he eats by fruit शिवमः चमसेन खादति शिवमः फलेन ताडयति he hits you with fruit what they will tell cut sir कट चुरिकया कर्तयति yes sir शिवमः चूरी करे एतेन फल काटति फलं कर्तयति yes sir पंचवाक्यानि केन किं करोति पेन कलम कलमेन लेखन्या अहं कलमेन लिखामि अहं पुस्तकानि पठामि अहं पुस्तकेन पठामि खलु yes sir sir what you will tell for toys अहं
वदन्तु दूरभाषया संस्कृत सर किं वाइस वाणी वचनम शब्दम He's saying toys. He's selling toys, sir. टॉयज क्रीडनकम सर खिलौने क्रीडनकम सह क्रीडनकेन क्रीडति खलु सर अहम दूरभाषायन्त्रेण पठति पठामि अहं दूरभाषा पठामि यन्त्रेण पठामि पठामि अहं कंप्यूटर यन्त्रेण पाठयामि गट इट yes sir by which you do that is तृतीया विभक्ति खलु एवं Yes, sir. today we have learned by what we do there we use the tritiya vibhakti